अथ शिवपुराणान्तर्गतं श्रीशिवसहस्रनामस्तोत्रम्। सूत उवाच। श्रूयताम्भोरिषि श्रेष्ठ येन तुष्टो महेश्वरः तदहं कथयाम्यद्य शिवं नाम सहस्रकम्। श्रीविष्णुरुवाच। ॐ शिवो हरो मृडो रुद्रः पुष्करः पुष्पलोचनः अर्थिगम्यः सदाचारः शर्वः शम्भुर्महेश्वरा चन्द्रापीडश्चन्द्रमौलिर्विश्वं विश्वम्भरेश्वरा वेदान्तसारसन्दोहा कपाली नीललोहिता ध्यानाधारो परिच्छेद्यो गौरीभर्ता गणेश्वरा अष्टमूर्तिर्विश्वमूर्तिस्त्रिवर्गः स्वर्गसाधना ज्ञानगम्यो दृढप्रज्ञो देवदेवस्त्रिलोचनः वामदेवो महादेवः पटुः परिवृडो दृढः विश्वरूपो विरूपाक्षो वागीशः शुचिसत्तमा सर्वप्रमाणसंवादी वृषाङ्को वृषवाहना ईशः पिनाकी खट्वाङ्गे चित्रवेशश्चिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्मा च धूर्जटिः कालकालः कृत्तिवासः सुभगः प्रणवात्मकः उन्नद्रः पुरुषो जुस्यो दुर्वासाः पुरशासना दिव्यायुधः स्कन्दगुरुः परमेष्ठी परात्परः अनादिमध्यनिधनो गिरीशो गिरिजाधवः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमो मृदुः समाधिवेद्यः कोदण्डी नीलकण्ठः परश्वधी विशालाक्षो मृगव्याधा सुरेशः सूर्यतापना धर्मधाम क्षमाक्षेत्रम् भगवान् भगनेत्रभेद उग्रः पशुपतिस्ताक्षः प्रियभक्तः परन्तपः दाता दयाकरो दक्षः कपर्दी कामशासना शमशाननिलयः सूक्ष्मः शमशानस्थो महेश्वरा लोककर्ता मृगपतिर्महाकर्ता महौषधिः सोमपो मृतपः सौम्यो महातेजा महाद्युतिः तेजोमयो मृतमयो अन्नमयश्च सुधापतिः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी अजातशत्रुरालोका सम्भाव्यो हव्यवाहना लोककारो वेदकरः सूत्रकारः सनातनः महर्षिः कपिलाचार्यो विश्वदीप्तिस्त्रिलोचनः पिनाकपाणिर्भूदेवः स्वस्तिदः स्वस्तिकृत्सुधीः धात्रिधामा धामकरः सर्वगः सर्वगोचरः ब्रह्मसृग्विश्वसृक्सर्गः कर्णिकारप्रियः कविः शाखो विशाखो गोशाखा शिवोऽभिषगनोत्तमा गङ्गाप्लवोदको भव्यः पुष्कलः स्थपतिः स्थिरः विजितात्मा विधेयात्मा भूतवाहनसारथिः सगणो गणकायश्च सुकीर्तिश्चिन्न संशया कामदेवः कामपालो भस्मोद्धूलितविग्रहः भस्मप्रियो भस्मशायी कामी कान्तः कृतागमः समावर्तो निवृत्तात्मा धर्मपुञ्जः सदाशिवः अकल्मषश्च पुण्यात्मा चतुर्बाहुर्दुरासदः दुर्लभो दुर्गमो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुतन्तुस्तन्तुवर्धनः शुभांगो लोकसारंगो जगदीशो जनार्दनः भस्मशुद्धिकरो मेरो रोजस्वी शुद्धविग्रह असाध्यः साधु साध्यश्च भृत्यमर्कटरूपधृक्
हिरण्यरेताः पौराणो रिपुजीवहरो बली महाहृदो महागर्तः सिद्धो वृन्दारवन्दितः व्याघ्रचर्माम्बरो व्याली महाभूतो महानिधिः अमृतोऽमृतपः श्रीमान् पाञ्चजन्यः प्रभञ्जनः पञ्चविंशतितत्त्वस्थः परिजातः परात्परः सुलभः सुव्रतः शूरो वाङ्मयैकनिधिर्निधिः वर्णाश्रमगुरुर्वर्णी शत्रुजिच्छत्रुतापनः आश्रमः शपणः श्यामो ज्ञानवान् चलेश्वरः प्रमाणभूतो दुर्गेयः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणः शशिगुणाकरः सत्यः सत्यपरो दीनो धर्माङ्गो धर्मशासना अनन्तदृष्टिरानन्दो दण्डो दमयिता दमः अभिचार्यो महामायो विश्वकर्म विशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नो जितकामो जितप्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजापतिः तरस्वी तारको धीमान् प्रधानः प्रभुरव्ययः लोकपालोऽन्तर्हितात्मा कल्पादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञो नियमो नियताश्रयः चन्द्रः सूर्यः शनिः केतुर्वराङ्गो विद्रुमच्छविः भक्तिवस्यः परं ब्रह्म मृगबाणार्पणो नघः अद्रिरद्यालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालयस्तुष्टो मङ्गल्यो मङ्गलावृतः महातपा दीर्घतपाः स्थविष्ठः स्थविरो ध्रुवः अह संवत्सरो व्याप्तिः प्रमाणं परमं तपः संवत्सरकरो मन्त्रः प्रत्ययः सर्वतापनः अजः सर्वेश्वरः सिद्धो महातेजा महाबलः योगी योग्यो महारेताः सिद्धिः सर्वादिरग्रः वसुर्वसुमनाः सत्यः सर्वपापहरो हरः सुकीर्तिः शोभनः स्त्रग्वी वेदाङ्गो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनाथो दुराधरः अमृतः शाश्वतः शान्तो बाणहस्तः प्रतापवान् कमण्डलुधरो धन्वी ह्यवाङ्मनसगोचरः अतीन्द्रियो महामायः सर्ववासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् सर्वाचार्यमनोगतिः बहुश्रुतिर्महामायो नियतात्मा ध्रुवो ध्रुवः ओजस्तेजोद्युतिधरो जनकः सर्वशासकः नृत्यप्रियो नृत्यनित्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरो बुधो मन्त्रः समानः सारसंप्लवः युगादिकृद्युगावर्तो गम्भीरो वृषवाहनः इष्टो विशिष्टः शिष्टेष्टः सुलभः सारशोधनः तीर्थरूपस्तीर्थनामा तीर्थदृश्यस्तु तीर्थदः अपां निधिरधिष्ठानं विजयो जयकालवेत् प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरिः विमोचनः सुरगणो विद्वेषो बिन्दुसंश्रयः वातरूपो मलोन्मायी विकर्ता गहनो गुहा करणं कारणं कर्ता सर्वबन्धविमोचनः व्यवसायो व्यवस्थानः स्थानदो जगदादिजः गुरुदो ललितो भेदो भवात्मात्मनि संस्थितः वीरेश्वरो वीरभद्रो वीरासनविधिर्गुरुः
वीरचूडामणिर्वेत्ता चिदानन्दो नदीधरः आज्ञाधारस्त्रिशूली च शिपिविष्टः शिवालयः वालखिल्यो महावीरस्तिग्मांशुर्बधिरः खगा अभिरामः सुशरणः सुब्रह्मण्यः सुधापतिः मघवान् कौशिको गोमान् विरामः सर्वसाधनः ललाटाक्षो विश्वदेहः सारः संसारचक्रभृत् अमोघदण्डी मध्यस्थो हिरण्यो ब्रह्मवर्चसः परमार्थः परो मायी शम्बरो व्याघ्रलोचनः रुचिर्बहुरुचिर्वैद्यो वाचस्पतिरहस्पतिः रविर्विरोचनः स्कन्दः शास्ता वैवस्वतो यमः युक्तिरुन्नतकीर्तिश्च सानुरागः पुरञ्जयः कैलासाधिपतिः कान्तः सविता रविलोचनः विश्वोत्तमो वीतभयो विश्वभर्ता निवारतः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरस्रवो विश्वसहो ध्येयो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः विज्ञेयो दुःसहो भवः अनादिर्भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरो रुचिराङ्गदः जननो जनजन्मादिः प्रीतिमान् नीतिमान् ध्रुवः वसिष्ठः कश्यपो भानुर्भीमो भीमपराक्रमः प्रणवः सत्पथाचारो महाकोशो महाधनः जन्माधिपो महादेवः सकलागमपारगः तत्त्वं तत्त्वविदेकात्मा विभुर्विष्णुविभूषणः ऋषिर्ब्राह्मण ऐश्वर्यं जन्म मृत्युजरातिगः पञ्चयज्ञसमुत्पत्तिर्विश्वेशो विमलोदयः आत्मयोनिरनाद्यन्तो वत्सलो भक्तलोकधृक् गायत्री वल्लभः प्रांशुर्विश्वावासः प्रभाकरः शिशुर्गिरिरतः सम्राट् सुषेणः सुरशत्रुः अनेमिरिष्टनेमिश्च मुकुन्दो विगतज्वरः स्वयं ज्योतिर्महाज्योतिस्तनुज्योतिरचञ्चलः पिङ्गलः कपिलश्मश्रुर्भालनेत्रस्त्रयीतनुः ज्ञानस्कन्दो महानेतिर्विश्वोत्पत्तिरुपप्लवः भगो विभस्वानादित्यो गतपारो बृहस्पतिः कल्याणगुणनामा च पापः पुण्यदर्शनः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः नक्षत्रमालीनाकेशः स्वाधिष्ठानः षडाश्रया पवित्रः पापहारी च मणिपुरो नभो गतिः हृत्पुण्डरीकमासीनः शक्रः शान्तो वृषाकपि उष्णो ग्रहपतिः कृष्णः समर्थो नर्थनाशनः अधर्मशत्रुरज्ञेयः पुरहूतः पुरस्रुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्धितैषे सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतरतो ध्वनिः आरोग्यो नयनाध्यक्षो विश्वामित्रो धनेश्वरः ब्रह्मज्योतिर्वसुधामा महाज्योतिरनुत्तमः मातामहो मातरिश्वा नभस्वान्नागहारधृक् पुलस्त्यः पुलहो गस्त्यो जातो कर्ण्यः पराशरः निरावरणनिर्वारो वैरञ्चो विष्टरस्रवाः आत्मभूर्निरुद्धोत्रिर्ज्ञानमूर्तिर्महायशाः लोकवीर अग्रणीर्वीरश्चण्डः सत्यपराक्रमः व्यालकल्पो महाकल्पः कल्पवृक्षः कलाधरः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोन्नतः आयुः शब्दपतिर्वाग्मी प्लवनः शिखिसारथिः असंसृष्टो तिथिः शत्रो प्रमाथे पादपासनः वसुस्रवाः कव्यवाः
प्रतप्तो विश्वभोजनः जप्यो जरादिशमनो लोहितश्च तनूनपात् वृषदश्वो नभो योनिः सुप्रतीकस्तमिस्रः निदाघस्तपनो मेघा भक्ष्यः परपुरञ्जयः सुखानिलः सुनिष्पन्नः सुरभिः शिशिरात्मका वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहना अंगिरा गुरुरात्रेयो विमलो विश्वपावना पावनः पुरजिच्छक्रस्त्रैविद्यो वरवाहनः मनोबुद्धिरहङ्कारः क्षेत्रज्ञः क्षेत्रपालकः जमदग्निर्बलनिधिर्विगालो विश्वगालवः अघोरोऽनुत्तरो यज्ञः श्रेयो निः श्रेयसप्रदः शैलो गगनकुन्दाभो दानवारिररिन्दमः चामुण्डो जनकश्चारुर्निश्शल्यो लोकशल्यधृक् चतुर्वेदश्चतुर्भावश्चतुरश्चतुरप्रियः आम्नायोऽथ समाम्नायस्तीर्थदेवः शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्णायको नेयो न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डीविरूपो विकृतो दण्डीनादिगुणोत्तमः पिङ्गलाक्षो हि बहुवक्षो नीलग्रीवो निरामयः सहस्रबाहु सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परञ्ज्योतिः पारम्पर्यफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः परावरज्ञो वरदो वरेण्यश्च महास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामित्रो देवासुरमहेश्वरः देवासुरेश्वरो दिव्यो देवासुरमहाश्रयः देवदेवो नयोचिन्त्यो देवतात्मात्मसम्भवः सद्यो महासुरव्याधो देवसिंहो दिवाकर विबुधाग्रचरः श्रेष्ठः सर्वदेवोत्तमोत्तमा शिवज्ञानरतः श्रीमान् शिखी श्रीपर्वतप्रियः वज्रहस्तः सिद्धखड्गो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपा नन्दी नन्दीश्वरो नन्तो नग्नव्रतधरः शुचिः लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो योगापः स्वधामा स्वगतः स्वर्गे स्वरः स्वरमयः स्वनः बाणाध्यक्षो बीजकर्ता कर्मकृद्धर्मसम्भवः दम्भो लोभोऽथ वैशम्भो सर्वभूतमहेश्वर शंशाननिलयस्त्र्यक्षः सेतुरप्रतिमाकृतिः लोकोत्तरस्फुटो लोकस्त्र्यम्बको नागभूषणः अन्धकारिर्मखद्वेषे विष्णुकन्धरपातनः हीनदोषोक्षयगुणो दक्षारिः पूषदन्तभेत् धूर्जटिः खण्डपरशुः सकलो निष्कलो नघः अकालः सकलाधारः पाण्डुराभो मृडो नटः पूर्णः पूरयिता पुण्यः सुकुमारः सुलोचनः सन्मार्गपः प्रियो धूर्तः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो जटिलो नियमेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुप्रदः सद्गतिः सिद्धिदः सिद्धिः सज्जातिः खलकण्टकः कलाधरो महाकाल भूतः सत्यपरायणः लोकलावण्यकर्ता च लोकोत्तरसुखालयः चन्द्रसञ्जीवनः शास्ता लोकग्राहो महाधिपा लोकबन्धुर्लोकनाथः कृतज्ञः कृत्तिभूषिता अनपायोऽक्षरः कान्तः सर्वशस्त्रभृताम्बरा तेजोमयोद्युतिधरो लोकमानी घृणार्णवः शुचिस्मितः प्रसन्नात्मा ह्यजेयो दुरतिक्रमः ज्योतिर्मयो जगन्नाथो निराकारो जलेश्वर
तुम्बवीणो महाकायो विशोकः शोकनाशना त्रिलोकपस्त्रिलोकेशः सर्वशुद्धिरधोक्षजः अव्यक्तलक्षणो देवो व्यक्तो व्यक्तो विशाम्पतिः परः शिवो वसुरनासा सारो मानधरो यमः ब्रह्मा विष्णुः प्रजापालो हंसो हंसगतिर्वया वेधा विधाता धाता च स्रष्टा हर्ता चतुर्मुखा कैलासशिखरावासे सर्वावासे सदा गतिः हिरण्यगर्भो द्रुहिणो भूतपालोऽथ भूपतिः सद्योगी योगविद्योगी वरदो ब्राह्मणप्रियः देवप्रियो देवनाथो देवको देवचिन्तकः विषमाक्षो विरूपाक्षो वृषदो वृषवर्धना निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवा दर्पः दर्पदो दृप्ता सर्वार्थपरिवर्तकः सहस्रार्चिर्भूतिभूषः स्निग्धाकृतिरदक्षिणः भूतभव्यभवन्नाथो विभवो भूतिनाशना अर्थोऽनर्थो महाकोश परकार्यैकपण्डिता निष्कण्टकः कृतानन्दो निर्व्याजो व्याजमर्दना सत्त्ववान् सात्विकः सत्यः कृतस्नेहः कृतागमः अकम्पितो गुणग्राही नैकात्मा नैककर्मकृत् सुप्रीतः सुखदः सूक्ष्म सुकरो दक्षिणानिलः नन्दीस्कन्दोधरो धुर्यः प्रकटप्रीतिवर्धनः अपराजितः सर्वसहो गोविन्दः सत्त्ववाहना अधृतः स्वधृतः सिद्धः पूतमूर्तिर्यशोधना वराहशृङ्गधृक्शृङ्गी बलवानेकनायकः श्रुतिप्रकाशः श्रुतिमान् एकबन्धुरनेकधृक् श्रीवत्सलशिवारम्भ शान्तभद्रा समो यशः भूयशो भूषणो भूतिर्भूतिकृद्भूतभावना अकम्पो भक्तिकायस्तु कालहानिकलाविभुः सत्यव्रती महात्यागी नित्यः शान्तिपरायणा परार्थवृत्तिर्वरदो विरक्तस्तु विशारदा शुभदः शुभकर्ता च शुभनामा शुभः स्वयम् अनर्थितो गुणग्राही ह्यकर्ता कनकप्रभा स्वभावभद्रो मध्यस्था शत्रुघ्नो विघ्ननाशना शिखण्डी कवची शूले जटे मुण्डे च कुण्डले अमृत्युः सर्वदृक्सिंहस्तेजोराशिर्महामणि असङ्ख्येयो प्रमेयात्मा वीर्यवान् वीर्यकोविदा वेद्यश्च वै वियोगात्मा परावरमुनीश्वरा अनुत्तमो दुराधर्षो मधुरः प्रियदर्शना सुरेशः शरणः सर्वः शब्दः प्रतपताम्बरः कालपक्षः कालकालः सुकृते कृतवासुकिः महेश्वासो महीभर्ता निष्कलङ्को वृशृङ्खला द्युमणिस्तरणिर्धन्या सिद्धिदः सिद्धिसाधना विश्वतः सम्प्रवृतस्तो व्यूढोरस्को महाभुजा सर्वयोनिर्निरातङ्को नरनारायणप्रिया निर्लेपो यतिसङ्गात्मा निर्व्यङ्गो व्यङ्गनाशना स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिर्निराकुलः निर्वद्यमयोपायो विद्याराशिश्च सत्कृतः प्रशान्तबुद्धिरक्षुण्णः सङ्ग्रहो नित्यसुन्दरा वैयाग्रधुर्यो धात्रीशः सङ्कल्पः शर्वरीपतिः परमार्थगुरुर्दत्तः सुरिराश्रितवत्सलः सोमो रसज्ञो रसदः सर्वसत्त्वावलम्बना एवं नाम्नां सहस्रेण तुष्टावहि हरं हरि प्रार्थयामास शम्भुं वै पूजयामास पङ्कजे ततः सकौतुकी शम्भुश्चकार चरितं द्विजाः महद्भूतं सुखकरं तदैव शृणुतादरात् सूत उवाच श्रूयतां भूरिषि श्रेष्ठ येन तुष्टो महेश्वरः तदहं कथयाम्यद्य शिवं नाम सहस्रकम्
श्रीविष्णुरुवाच ॐ शिवो हरो मृडो रुद्रः पुष्करः पुष्पलोचनः अर्थिगम्यः सदाचारः शर्वः शम्भुर्महेश्वरः चन्द्रापीडश्चन्द्रमौलिर्विश्वं विश्वम्भरेश्वरः वेदान्तसारसन्दोहः कपाली नीललोहिता ध्यानाधारो परिच्छेद्यो गौरीभर्ता गणेश्वरः अष्टमूर्तिर्विश्वमूर्तिस्त्रिवर्गः स्वर्गसाधना ज्ञानगम्यो दृढप्रज्ञो देवदेवस्त्रिलोचनः वामदेवो महादेवः पटुः परिवृडो दृढः विश्वरूपो विरूपाक्षो वागीशः शुचिसत्तमा सर्वप्रमाणसंवादी वृषाङ्को वृषवाहना ईशः पिनाकी खट्वाङ्गे चित्रवेशश्चिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्मा च धूर्जटिः कालकालः कृत्तिवासः सुभगः प्रणवात्मकः उन्नद्रः पुरुषो जुस्यो दुर्वासाः पुरशासना दिव्यायुधः स्कन्दगुरुः परमेष्ठी परात्परः अनादिमध्यनिधनो गिरीशो गिरिजाधवः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमो मृदुः समाधिवेद्यः कोदण्डी नीलकण्ठः परश्वधी विशालाक्षो मृगव्याधा सुरेशः सूर्यतापना धर्मधाम क्षमाक्षेत्रं भगवान् भगनेत्रभेद उग्रः पशुपतिस्ताक्षः प्रियभक्तः परन्तपः दाता दयाकरो दक्षः कपर्दी कामशासना शमशाननिलयः सूक्ष्मः शमशानस्थो महेश्वरः लोककर्ता मृगपतिर्महाकर्ता महौषधिः सोमपो मृतपः सौम्यो महातेजा महाद्युतिः तेजोमयो मृतमयो अन्नमयश्च सुधापतिः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी अजातशत्रुरालोका सम्भाव्यो हव्यवाहना लोककारो वेदकरः सूत्रकारः सनातनः महर्षिः कपिलाचार्यो विश्वदीप्तिस्त्रिलोचनः पिनाकपाणिर्भूदेवः स्वस्तिदः स्वस्तिकृत्सुधीः धात्रिधामा धामकरः सर्वगः सर्वगोचरः ब्रह्मसृग्विश्वसृक्सर्गः कर्णिकारप्रियः कविः शाखो विशाखो गोशाखा शिवोऽभिषगनोत्तमा गङ्गाप्लवोदको भव्यः पुष्कलः स्थपतिः स्थिरः विजितात्मा विधेयात्मा भूतवाहनसारथिः सगणो गणकायश्च सुकीर्तिश्चिन्न संशया कामदेवः कामपालो भस्मोद्धूलितविग्रहः भस्मप्रियो भस्मशायी कामी कान्तः कृतागमः समावर्तो निवृत्तात्मा धर्मपुञ्जः सदाशिवः अकल्मषश्च पुण्यात्मा चतुर्बाहुर्दुरासदः दुर्लभो दुर्गमो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुतन्तुस्तन्तुवर्धनः शुभाङ्गो लोकसारङ्गो जगदीशो जनार्दनः भस्मशुद्धिकरो मेरो रोजस्वी शुद्धविग्रहः असाध्यः साधुसाध्यश्च भृत्यमर्कटरूपधृक् हिरण्यरेताः पौराणो रिपुजीवहरो बली महाहृदो महागर्तः सिद्धो वृन्दारवन्दितः व्याघ्रचर्माम्बरो व्याली महाभूतो महानिधिः अमृतोऽमृतपः श्रीमान्
पाञ्चजन्यः प्रभञ्जनः पञ्चविंशतितत्त्वस्थः परिजातः परात्परः सुलभः सुव्रतः शूरो वाङ्मयैकनिधिर्निधिः वर्णाश्रमगुरुर्वर्णी शत्रुजिच्छत्रुतापनः आश्रमः शपणः श्यामो ज्ञानवान् चलेश्वरः प्रमाणभूतो दुर्गेयः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणः शशिगुणाकरः सत्यः सत्यपरो दीनो धर्माङ्गो धर्मशासना अनन्तदृष्टिरानन्दो दण्डो दमयिता दमः अभिचार्यो महामायो विश्वकर्म विशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नो जितकामो जितप्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजापतिः तरस्वेतारको धीमान् प्रधानः प्रभुरव्ययः लोकपालोऽन्तर्हितात्मा कल्पादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञो नियमो नियताश्रयः चन्द्रः सूर्यः शनिः केतुर्वराङ्गो विद्रुमच्छविः भक्तिवस्यः परं ब्रह्म मृगबाणार्पणो नघः अद्रिरद्यालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालयस्तुष्टो मङ्गल्यो मङ्गलावृतः महातपा दीर्घतपाः स्थविष्ठः स्थविरो ध्रुवः अह संवत्सरो व्याप्तिः प्रमाणं परमं तपः संवत्सरकरो मन्त्रः प्रत्ययः सर्वतापनः अजः सर्वेश्वरः सिद्धो महातेजा महाबलः योगी योग्यो महारेताः सिद्धिः सर्वादिरग्रः वसुर्वसुमनाः सत्यः सर्वपापहरो हरः सुकीर्तिः शोभनः स्त्रग्वी वेदाङ्गो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनाथो दुराधरः अमृतः शाश्वतः शान्तो बाणहस्तः प्रतापवान् कमण्डलुधरो धन्वी ह्यवाङ्मनसगोचरः अतीन्द्रियो महामायः सर्ववासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् सर्वाचार्यमनोगतिः बहुश्रुतिर्महामायो नियतात्मा ध्रुवो ध्रुवः ओजस्तेजोद्युतिधरो जनकः सर्वशासकः नृत्यप्रियो नृत्यनित्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरो बुधो मन्त्रः समानः सारसंप्लवः युगादिकृद्युगावर्तो गम्भीरो वृषवाहनः इष्टो विशिष्टः शिष्टेष्टः सुलभः सारशोधनः तीर्थरूपस्तीर्थनामा तीर्थदृश्यस्तु तीर्थदः अपां निधिरधिष्ठानं विजयो जयकालवेत् प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरिः विमोचनः सुरगणो विद्येशो बिन्दुसंश्रयः वातरूपो मलोन्मायी विकर्ता गहनो गुहा करणं कारणं कर्ता सर्वबन्धविमोचनः व्यवसायो व्यवस्थानः स्थानदो जगदादिजः गुरुदो ललितो भेदो भवात्मात्मनि संस्थितः वीरेश्वरो वीरभद्रो वीरासनविधिर्गुरुः वीरचूडामणिर्वेत्ता चिदानन्दो नदीधरः आज्ञाधारस्त्रिशूली च शिपिविष्टः शिवालयः वालखिल्यो महावीरस्तिग्मांशुर्बधिरः खगा अभिरामः सुशरणः
सुब्रह्मण्यः सुधापतिः मघवान् कौशिको गोमान् विरामः सर्वसाधनः ललाटाक्षो विश्वदेहः सारः संसारचक्रभृत् अमोघदण्डी मध्यस्थो हिरण्यो ब्रह्मवर्चसः परमार्थः परो मायी शम्बरो व्याघ्रलोचनः रुचिर्बहुरुचिर्वैद्यो वाचस्पतिरहस्पतिः रविर्विरोचनः स्कन्दः शास्ता वैवस्वतो यमः युक्तिरुन्नतकीर्तिश्च सानुरागः पुरञ्जयः कैलासाधिपतिः कान्तः सवितारविलोचनः विश्वोत्तमो वीतभयो विश्वभर्ता निवारतः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरस्रवो विश्वसहो ध्येयो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः विज्ञेयो दुःसहो भवः अनादिर्भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरो रुचिराङ्गदः जननो जनजन्मादिः प्रीतिमान् नीतिमान् ध्रुवः वसिष्ठः कश्यपो भानुर्भीमो भीमपराक्रमः प्रणवः सत्पथाचारो महाकोशो महाधनः जन्माधिपो महादेवः सकलागमपारगः तत्त्वं तत्त्वविदेकात्मा विभुर्विष्णुविभूषणः ऋषिर्ब्राह्मण ऐश्वर्यं जन्म मृत्युजरातिगः पञ्चयज्ञसमुत्पत्तिर्विश्वेशो विमलोदयः आत्मयोनिरनाद्यन्तो वत्सलो भक्तलोकधृक् गायत्री वल्लभः प्रांशुर्विश्वावासः प्रभाकरः शिशुर्गिरिरतः सम्राट् सुषेणः सुरशत्रुः अनेमिरिष्टनेमिश्च मुकुन्दो विगतज्वरः स्वयं ज्योतिर्महाज्योतिस्तनुज्योतिरचञ्चलः पिङ्गलः कपिलश्मश्रुर्भालनेत्रस्त्रयीतनुः ज्ञानस्कन्दो महानीतिर्विश्वोत्पत्तिरुपप्लवः भगो विवस्वानादित्यो गतपारो बृहस्पतिः कल्याणगुणनामा च पापः पुण्यदर्शनः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः नक्षत्रमालीनाकेशः स्वाधिष्ठानः षडाश्रया पवित्रः पापहारी च मणिपुरो नभोगतिः हृत्पुण्डरीकमासीनः शक्रः शान्तो वृषाकपि उष्णो ग्रहपतिः कृष्णः समर्थो नर्थनाशनः अधर्मशत्रुरज्ञेयः पुरहूतः पुरस्रुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्धितैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतरतो ध्वनिः आरोग्यो नयनाध्यक्षो विश्वामित्रो धनेश्वरः ब्रह्मज्योतिर्वसुधामा महाज्योतिरनुत्तमः मातामहो मातरिश्वा नभस्वान्नागहारधृक् पुलस्त्यः पुलहो गस्त्यो जातो कर्ण्यः पराशरः निरावरणनिर्वारो वैरञ्चो विष्टरस्रवाः आत्मभूर्निरुद्धोत्रिर्ज्ञानमूर्तिर्महायशाः लोकवीर अग्रणीर्वीरश्चण्डः सत्यपराक्रमः व्यालकल्पो महाकल्पः कल्पवृक्षः कलाधरः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोन्नतः आयुः शब्दपतिर्वाग्मी प्लवनः शिखिसारथिः असंसृष्टो तिथिः शत्रो प्रमाथे पादपासनः वसुस्रवाः कव्यवाः प्रतप्तो विश्वभोजनः जप्यो जरादिशमनो लोहितश्च तनूनपात् वृषदश्वो नभो योनिः सुप्रतीकस्तमिस्रः निदाघस्तपनो मेघा भक्ष्यः परपुरञ्जयः
सुखानिलः सुनिष्पन्नः सुरभिः शिशिरात्मका वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहना अंगिरा गुरुरात्रेयो विमलो विश्वपावना पावनः पुरजिच्छक्रस्त्रैविद्यो वरवाहनः मनोबुद्धिरहङ्कारः क्षेत्रज्ञः क्षेत्रपालकः जमदग्निर्बलनिधिर्विगालो विश्वगालवः अघोरोऽनुत्तरो यज्ञः श्रेयो निः श्रेयसप्रदः शैलो गगनकुन्दाभो दानवारिररिन्दमः चामुण्डो जनकश्चारुर्निश्शल्यो लोकशल्यधृक् चतुर्वेदश्चतुर्भावश्चतुरश्चतुरप्रियः आम्नायोऽथ समाम्नायस्तीर्थदेवः शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्णायको नेयो न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डीविरूपो विकृतो दण्डीनादिगुणोत्तमः पिङ्गलाक्षो हि बहुवक्षो नीलग्रीवो निरामयः सहस्रबाहु सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परञ्ज्योतिः पारम्पर्यफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः परावरज्ञो वरदो वरेण्यश्च महास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामित्रो देवासुरमहेश्वरः देवासुरेश्वरो दिव्यो देवासुरमहाश्रयः देवदेवो न योचिन्त्यो देवतात्मात्मसम्भवः सद्यो महासुरव्याधो देवसिंहो दिवाकर विबुधाग्रचरः श्रेष्ठः सर्वदेवोत्तमोत्तमा शिवज्ञानरतः श्रीमान् शिखी श्रीपर्वतप्रियः वज्रहस्तः सिद्धखड्गो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपा नन्दी नन्दीश्वरो नन्तो नग्नव्रतधरः शुचिः लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो योगापः स्वधामा स्वगतः स्वर्गे स्वरः स्वरमयः स्वनः बाणाध्यक्षो बीजकर्ता कर्मकृद्धर्मसम्भवः दम्भो लोभोऽथ वैशम्भो सर्वभूतमहेश्वर शंशाननिलयस्त्र्यक्षः सेतुरप्रतिमाकृतिः लोकोत्तरस्फुटो लोकस्त्र्यम्बको नागभूषणः अन्धकारिर्मखद्वेषे विष्णुकन्धरपातनः हीनदोषोक्षयगुणो दक्षारिः पूषदन्तभेत् धूर्जटिः खण्डपरशुः सकलो निष्कलो नघः अकालः सकलाधारः पाण्डुराभो मृडो नटः पूर्णः पूरयिता पुण्यः सुकुमारः सुलोचनः सन्मार्गपः प्रियो धूर्तः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो जटिलो नियमेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुप्रदः सद्गतिः सिद्धिदः सिद्धिः सज्जातिः खलकण्टकः कलाधरो महाकाल भूतः सत्यपरायणः लोकलावण्यकर्ता च लोकोत्तरसुखालयः चन्द्रसञ्जीवनः शास्ता लोकग्राहो महाधिपा लोकबन्धुर्लोकनाथः कृतज्ञः कृत्तिभूषिता अनपायोऽक्षरः कान्तः सर्वशस्त्रभृताम्बरा तेजोमयोद्युतिधरो लोकमानी घृणार्णवः शुचिस्मितः प्रसन्नात्मा ह्यजेयो दुरतिक्रमः ज्योतिर्मयो जगन्नाथो निराकारो जलेश्वर तुम्बवीणो महाकायो विशोकः शोकनाशना त्रिलोकपस्त्रिलोकेशः सर्वशुद्धिरधोक्षजः अव्यक्तलक्षणो देवो
व्यक्तो व्यक्तो विशाम्पतिः परः शिवो वसुरनासा सारो मानधरो यमः ब्रह्मा विष्णुः प्रजापालो हंसो हंसगतिर्वय वेधा विधाता धाता च स्रष्टा हर्ता चतुर्मुखा कैलासशिखरावासे सर्वावासे सदा गतिः हिरण्यगर्भो द्रुहिणो भूतपालोऽथ भूपतिः सद्योगी योगविद्योगी वरदो ब्राह्मणप्रियः देवप्रियो देवनाथो देवको देवचिन्तकः विषमाक्षो विरूपाक्षो वृषदो वृषवर्धना निर्ममो निरहङ्कारो निर्मोहो निरुपद्रव दर्पः दर्पदो दृप्ता सर्वार्थपरिवर्तकः सहस्रार्चिर्भूतिभूषः स्निग्धाकृतिरदक्षिणः भूतभव्यभवन्नाथो विभवो भूतिनाशना अर्थोऽनर्थो महाकोश परकार्यैकपण्डिता निष्कण्टकः कृतानन्दो निर्व्याजो व्याजमर्दना सत्त्ववान् सात्विकः सत्यः कृतस्नेहः कृतागमः अकम्पितो गुणग्राही नैकात्मा नैककर्मकृत् सुप्रीतः सुखदः सूक्ष्म सुकरो दक्षिणानिलः नन्दीस्कन्दोधरो धुर्यः प्रकटप्रीतिवर्धनः अपराजितः सर्वसहो गोविन्दः सत्त्ववाहना अधृतः स्वधृतः सिद्धः पूतमूर्तिर्यशोधना वराहशृङ्गधृक्शृङ्गी बलवानेकनायकः श्रुतिप्रकाशः श्रुतिमान एकबन्धुर अनेकधृक् श्रीवत्सलशिवारम्भ शान्तभद्रा समो यश भूयशो भूषणो भूतिर्भूतिकृद्भूतभावना अकम्पो भक्तिकायस्तु कालहानिकलाविभुः सत्यव्रती महात्यागी नित्यः शान्तिपरायणा परार्थवृत्तिर्वरदो विरक्तस्तु विशारदा शुभदः शुभकर्ता च शुभनामा शुभः स्वयम् अनर्थितो गुणग्राही ह्यकर्ता कनकप्रभा स्वभावभद्रो मध्यस्था शत्रुघ्नो विघ्ननाशना शिखण्डी कवची शूले जटे मुण्डे च कुण्डले अमृत्युः सर्वदृक्सिंहस्तेजोराशिर्महामणि असङ्ख्येयो प्रमेयात्मा वीर्यवान् वीर्यकोविदा वेद्यश्च वै वियोगात्मा परावरमुनीश्वर अनुत्तमो दुराधर्षो मधुरः प्रियदर्शना सुरेशः शरणः सर्वः शब्दः प्रतपताम्बरः कालपक्षः कालकालः सुकृते कृतवासुकिः महेश्वासो महीभर्ता निष्कलङ्को वृशृङ्खला द्युमणिस्तरणिर्धन्या सिद्धिदः सिद्धिसाधना विश्वतः सम्प्रवृतस्तो व्यूढोरस्को महाभुजा सर्वयोनिर्निरातङ्को नरनारायणप्रिया निर्लेपो यतिसङ्गात्मा निर्व्यङ्गो व्यङ्गनाशना स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिर्निराकुलः निर्वद्यमयोपायो विद्याराशिश्च सत्कृतः प्रशान्तबुद्धिरक्षुण्णः सङ्ग्रहो नित्यसुन्दरा वैयाग्रधुर्यो धात्रीशः सङ्कल्पः शर्वरीपतिः परमार्थगुरुर्दत्तः सुरिराश्रितवत्सलः सोमो रसज्ञो रसदः सर्वसत्त्वावलम्बना एवं नाम्नां सहस्रेण तुष्टावहि हरं हरि प्रार्थयामास शम्भुं वै पूजयामास पङ्कजे ततः सकौतुकी शम्भुश्चकार चरितं द्विजाः महद्भूतं सुखकरं तदैव शृणुतादरात् श्रीशिवमहापुराणे चतुर्थ्यां कोटिरुद्रसंहितायां शिवसहस्रनामवर्णनं श्रीशिवार्पणमस्तु।